भूधातुः परस्मैपदी लट् लकारः प्रथमपुरुषः एकवचनं भवति द्विवचनं भवतः बहुवचनं भवन्ति मध्यमपुरुषः एकवचनं भवसि द्विवचनं भवतः बहुवचनं भवता उत्तमपुरुषः एकवचनं भवामि द्विवचनं भवावः बहुवचनं भवामः अकारान्तः पुल्लिङ्गः बालशब्दः एकवचनं द्विवचनं बहुवचनं प्रथमा बालः बालौ बालाः संबोधना प्रथमा हे बाल हे बालौ हे बालाः द्वितीया बालं बालौ बालान् तृतीया बालेन बालाभ्यां बालैः चतुर्थी बालाय बालाभ्यां बालेभ्यः पंचमी बालात् बालाभ्यां बालेभ्यः षष्ठी बालस्य बालयोः बालानां सप्तमी बाले बालयोः बालेषु